रोगाय नमः, नागाय नमः, मुख्याय नमः, बडलाय नमः, सोमाय नमः, उग्रसेनाय नमः, डामराय नमः, द्वितीये नमः, सोमाय नमः, गुराय नमः, अदित्ये नमः, सवित्रे नमः, सविते नमः, विददाय नमः, दिवचाय नमः, जैतनाय नमः, वीतराय नमः, राजलक्ष्मणे नमः, रुद्राय नमः, पृथ्वीधराय नमः, ब्रह्मणे नमः, स्कन्दाय नमः, यर्मण्ये नमः, भुजङ्गाय नमः, तिलविच्छाय नमः, इन्द्राय नमः, अग्नये नमः, यमाय नमः, नैऋत्ये नमः, वरुणाय नमः, वायव्ये नमः, सोमाय नमः, ईश्वराय नमः, ब्रह्मणे नमः, अन्धकाय नमः, उग्रसेनाय नमः, डामराय नमः, महाबलाय नमः, तिलविच्छाय नमः, ऋतुकक्षाभ्यां नमः, त्रिपुराक्षाभ्यां नमः, अग्निवेतालाय नमः, असुरवेतालाय नमः।